महिम्नः पन्थानं मदनपरिपन्थप्रणयिनी प्रभुर्निर्णेतुं ते भवति यतमानोऽपि कतमः। तथापि श्रीकाञ्चीविहृतिरसिके कोऽपि मनसो विपाकस्त्वत्पादस्तुतिविधिषु जल्पाकयति माम्। गलग्राही पौरन्दरपुरवनीपल्लवरुचां धृतप्राथम्यानाम् अरुणमहसामादिमगुरुः समिन्धे बन्धुकस्तबकसहयुध्वा दिशि दिशि प्रसर्पन् कामाक्षाश्चरणकिरणानामरुणिमा मरालीनां यानाभ्यसनकलनामूलगुरवे दरिद्राणां त्राणव्यतिकरसुरोद्यानतरवे तमस्काण्डप्रौढिप्रकटनतिरस्कारपटवे जनोऽयं कामाक्षाश्चरणनलिनाय स्पृहयते। वहन्ती सैन्दूरीं सरणिमवनम्रामरपुरी पुरन्ध्री सीमन्ते कविकमलबालार्कसुषमा त्रयी सीमन्तिन्यास्तनतटनिचोलारुणपटी विभान्ति कामाक्षाः पदनलिनकान्तिर्विजयते। प्रणम्रीभूतस्य प्रणयकलहत्रस्तमनसः स्मरारातेश्चूडा वियति गृहमेधी हिमकरः ययोः सान्ध्यां कान्तिं वहति सुषमाभिश्चरणयोः तयोर्मे कामाक्ष्या हृदयमपतन्द्रं विहरताम्। ययोः पीठायन्ते विबुधमुकुटीनां पटलिकाः ययोः सौधायन्ते स्वयमुदयभाजो भणितयः ययोर्दासायन्ते सरसिजभवाद्याश्चरणयोः तयोर्मे कामाक्ष्याद्दिनमनुवरीवर्तु हृदयम्। नयन्ती सङ्कोचं सरसिजरुचं दिक्परिसरे सृजन्ती लौहित्यं नखकिरणचन्द्रार्थखचिता कवीन्द्राणां हृत्कैरवविकसनोद्योगजननी स्फुरन्ती कामाक्षाश्चरणरुचिसन्ध्या विजयते। विरावैर्माञ्जीरैः किमपि कथयन्तीव मधुरं पुरस्तादानम्रे पुरविजयिनी स्मेरवदने वयस्येव प्रौढा शिथिलयति या प्रेमकलह प्ररोहं कामाक्षाश्चरणयुगली सा विजयते। सुपर्वस्त्रीलोलालकपरिचितं षट्पदकुलैः स्फुरल्लाक्षारागं तरुणतरणी ज्योतिररुणैः भृतं कान्त्यम्भोभिर्विसुमरमरन्दैः सरसिजैः विधत्ते कामाक्षाश्चरणयुगलं बन्धुपदवीं। रजःसंसर्गेऽपि स्थितमरजसामेव हृदये परं रक्तत्वेन स्थितमपि विरक्तैकशरणम् अलभ्यं मन्दानां दधदपि सदा मन्दगतितां विधत्ते कामाक्षाश्चरणयुगमाश्चर्यलहरीं। जटाला मञ्जीरस्फुरदरुणरत्नांशुनिकरैः निषीदन्ति मध्ये नखरुचिझरी गाङ्गपयसां जगत्त्राणं कर्तुं मम जननि कामाक्षि नियतं तपश्चर्यां धत्ते तव चरणपाथोजयुगली। तुलाकोटिद्वन्द्वक्वणितभणिता भीतिवचसोः विनम्रं कामाक्षि विसृमरमहः पाटलितयोः क्षणं विन्यासेन क्षपिततमसोर्मे ललितयोः पुनीयान्मूर्धानं पुरहरपुरन्ध्रीचरणयोः भवानि द्रुह्येतां भवनिभिडितेभ्यो मम मुहुः तमो व्यामोहेभ्यस्तव जननि कामाक्षि चरणौ। ययोर्लाक्षा बिन्दुस्फुरणधरणाद्धूर्जटिजटा कुटीराशोणाङ्कं वहति वपुरेणाङ्ककलिका पवित्री कुर्युन्नः पदतलभुवः पाटलरुचः परागास्ते पापप्रशमनधुरीणाः परशिवे कणं लब्धुं येषां निजशिरसि कामाक्षि विवशा वलन्तो व्यातन्वन्त्यहमहमिकां माधवमुखाः बलाकामालाभिर्नखरुचिमयीभिः परिवृते विनम्रस्वर्णारी विकचकचकालाम्बुदकुले स्फुरन्तः कामाक्षि स्फुटदलितबन्धूकसुहृदः तटिल्लेखायन्ते तव चरणपाथोजकिरणाः।